संवर्धयत् कविकुलकरम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनय श्रुतम् संस्थानमित्रा जयतु भुवि उत्तरे प्रदेशजमातुतम् वसुधादिकवि कमनीय रचना सारकं गुणिमन्दिरम् भवभूति पञ्चम वेद भारत भाव भामन चंदिरम कवि कालिदास कला कलापम दर्शयात् कवि संश्रितम् संस्थानमिता जयतु भुवि उत्तर प्रदेशजमातुतम् प्राकृत कवित्व विकासकं मृदुपालिकाव्य विभावकम् पथ संसर्जकं प्रादेशिकं गुरुदर्शकम् भाषा प्रसारण धर्मनीतम् लौकिकं बुधभावितम् संस्थानमिते जयतु भुवि उत्तर प्रदेशजमातुतम् योग प्रयोग पुरोहितादि सुराष्ट्र वैभव रक्षकम् निद्रानिमीलित चक्षुषां द्रुतमेव नेत्र विमोचकम् साहित्य दर्शन मूलभित्ति नवीन कवि गुण शोधकम् संस्थानमित जयतु भुवि उत्तर प्रदेशजमातुतम् उत्तर प्रदेशजमातुतम्। धन्यवाद गुरु। भवत्यै अपि नैकैः धन्यवादः महोदयायै। कार्यक्रमस्य अस्मिन्नेव क्रमे अहम् अग्रे समागतानाम् अतिथीनां स्वागतगीतस्य निमित्तं मेरठ जनपदतः सोनिका रानी भगिनीम् आह्वयामि। महोदया भवती अत्र आगत्य स्वागतगीतं प्रस्तौतु। धन्यवादः भगिनी। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय त्वदीयं स्वागतं कुर्मः। गुरुगिर्वाणी भाषाया त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतं मेतत् इयं मङ्गलमयी वेला वयं यद् बालिका एते त्वदीयं स्वागतं कुर्मः। त्वदीयं स्वागतं कुर्मः। न काचिद् भावना भक्तिः न काचित् साधना शक्तिः परं श्रद्धा
कुसुमाञ्जलिः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः किमधिकं ब्रूमहे श्रीमन् निवेदन् मेतदेवैकम् न बालावे स्मृतिं नेया त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। धन्यवादः भगिनी। बहुशः धन्यवादाः भवत्यै महोदयाय। अधुना समागतानाम् अतिथीनां वाक्समूहोऽपि आतिथ्यं विधातुं कर्णपुरतः सन्ध्या गुप्ता महोदयां प्रार्थयामि। महोदया कृपया समागतेभ्यः अभिनन्दनं करोतु। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। नमः सभायै सभापतिभ्यश्च। गीता गौरवम् आधृत्य गीता सुगीता कर्तव्या कार्यक्रमे भवतः सर्वान् अहं सन्ध्या सादरं स्वागतीकरोमि। अस्माकं सनातन संस्कृतिः यत् अतिथि देवो भव इति एतदेव शास्त्रवचनं वयं परिपालयेम। अहम् अस्मिन् सत्रे विराजमानाः दशाधिकं केन्द्रेषु प्रशिक्षणदातारः गृहे गृहे संस्कृतम् इति योजनायाः समन्वयकः संस्कृत साहित्य विचक्षणं रसछन्दालङ्कारयुक्त वाक् सर्वदा स्नेहभाषिण्याः ऑनलाइन प्रशिक्षण समन्विकायाः सुश्री राधा शर्मा महोदयायाः प्रणतिपूर्वकं हार्दं स्वागतम् अभिनन्दनं च करोमि। दिव्यरञ्जकैः प्रयासैः शिक्षक शैक्षिक मार्गदर्शनं कुर्वतः संस्कृत विदुषः प्रान्त महाविद्यालय प्रमुख संस्कृत भारती कोरोना काले 400 जनानां कृते संस्कृतस्य प्रशिक्षणं कारितवन्तः श्रीमन्तः दिव्यरञ्जन महोदयस्य वाक्स्तुमनोभिः हार्दं स्वागतम् अभिनन्दनं च करोमि। नित्यं निरन्तरं संस्कृत समुपासनायां निमग्नस्य व्याकरणकेसरिणः व्याकरणाचार्यः शिक्षाशास्त्री प्रशिक्षण समन्वयकः संपादक मंडल सदस्य संस्कृत संवाद पाक्षिक समाचार पत्रम दिल्ली एवं च कार्यकारिणी सदस्यः उत्तराखंड विद्वत् सभा श्रीमन्तः धीरज मैठाणी वर्यं कार्तज्ञपूर्वकं हार्दं स्वागतम् अभिनन्दनं च करोमि। धन्यवादः। कोटिशः धन्यवादः महोदयाय। भारतामृत सर्वस्वं विष्णुवक्त्रादिं श्रुतं गीता गङ्गोत्कं पीत्वा पुनर्जन्म न विद्यते इत्येतादृशी गीतायाः महात्म्यं वर्णयितुं प्रयागराजतः रमान्योपानि महोदयाम् आकारयामि। कृपया अत्र आगत्य मङ्गलाचरणेन गीतायाः महात्म्यं वर्णयतु।
सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। एषा भगवद्गीतायाः आदि शंकराचार्येण वर्णिता अस्ति। ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता माहात्म्यम्। शास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति लोकादिवर्जितः। भगवद्गीता दिव्य साहित्यमस्ति। यः ध्याने भवति तथा गीतायाः उपदेशस्य पालनं करोति सः विष्णोः शरणं प्राप्नोति तथा तस्मिन् भयं रोगं न साध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनम्। मानवाः जले स्नानं कृत्वा नित्यप्रतिदिनं स्वस्य शुद्धिं कर्तुं शक्नुवन्ति, परन्तु यदि कोऽपि भगवद्गीतारूपी पवित्रगङ्गाजलेन एकवारमपि स्नानं करिष्यति या पठिष्यति चेत् सः मानवः भौतिकजीवनस्य मलिनात् सदैव मुक्तः भविष्यति। सकृद्गीताम्भसि स्नानं संसारमलनाशनम्। सा गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य पद्माद्विनिसृता। सा भगवतः मुखात् रचितमस्ति, अतएव कोऽपि अन्य वैदिकसाहित्यस्य अवलोकनं नास्ति। केवलं भगवद्गीतायाः उपरि ध्यानं दातव्यं तथा च मनोयोगेन तस्याः श्रवणं पाठं च करणीयम्। भारतामृतसर्वस्वं कृष्णोर्वक्त्राद्विनिःसृतं सा गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते। पुनर्जन्म न भवति। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः। दोग्धा कः? गोपालनन्दनः। पार्थो वत्सः सुधीर्भोक्ता गीतामृतं महत्। एकं शास्त्रं देवकी पुत्र तमेको देवो देवकी पुत्र एव। एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य। वयं किं करणीयम्? अस्माकं कृते उक्तवान् कि एकं मन्त्रं स प्रार्थना भवेत्। किं भवेत्? तस्य नामस्य कीर्तनं भवेत्। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। केवलम् एकमेव कार्यं भवेत्, भगवत्सेवा। धन्यवादः। स्वस्मेहं धन्यवादाः भवत्यै। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सा सुधीर्भोक्ता दुग्धं गीतामृतं महत्। अधुना गीतायाः उपरि वक्तव्यम् इति श्रवणस्य समयः समागतः। तस्य कृते अहं महोबा जनपदतः श्रीमन्तं मुकेशकुमारपाठकं महोदयं निवेदयामि यत् महोदय भवान् अत्र आगत्य अस्मान् सर्वान् अनुगृह्णन्तु। नमो नमः। नमो नमः सर्वेभ्यो। ध्येयं सदा परिभवाघ्नमवेत्ति दोहम् तीर्थास्पदं शिवविरञ्चिनुतं शरण्यम्।
भृत्यार्तिहं प्रणतपालिभवाद्विभूतम् वन्दे महापुरुषते चरणारविन्दम् वंशे विभूषितकरानवनीरदावा पीताम्बरदरुणबिम्बफलाधरोष्ठा पूर्णेन्दुसुन्दरमुखा धरविन्दनेत्रा कृष्णात् परं किमपि तत्त्वमहं न जाने वसुदेवसुतं देवं कंसचारूणमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। नमो नमः सर्वेभ्यो। एकः गीता सुगीता कर्तव्यम् किं मन्ये शास्त्र विस्तरै या स्वयं पद्मनाभस्य मुखं पद्मादिनस्तः। श्रीमद् भगवद गीता ईश्वरस्य मुखात् आगतः अस्ति, अतः अन्य वैदिक साहित्यस्य कश्चित् पाठनस्य आवश्यकता नास्ति। सा केवलं भगवद गीता ध्यानपूर्वकम् एकाग्रतया च श्रोतव्यं पठितुं च। वर्तमान युगे जनाः एतावन्तः व्यस्ताः सन्ति, लौकिक क्रियाकलापः यत् तेषां कृते सम्पूर्ण वैदिक साहित्यस्य अध्ययनं न सम्भवति, किन्तु तस्य आवश्यकता नास्ति। केवलम् एकमेव पुस्तकं श्रीमद्भगवद्गीता पर्याप्तं, यतः सर्वेषां वेदानां सारं गीता अस्ति, तथा च तस्य प्रचारः भगवान् श्रीकृष्णः एव। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमम् अवाम्यहम्। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र ते विजयो भूतिर्ध्रुवामीतिर्मतिर्ममः। यत्र योगेश्वरः कृष्णः अस्ति तथा च यत्र परमो धनुर्धरः अर्जुनः अस्ति तत्र निश्चितरूपेण ऐश्वर्य विजयः अस्ति। अलौकिक शक्तिः नीतिश्च अपि निवसति। श्रीमद्भगवद्गीता धृतराष्ट्रस्य जिज्ञासायाम् आरम्भः कृतवान् इति मम मतम्। सः महारथीनां सहायेन यथा भीष्म द्रोण कृपाचार्य स्वः पुत्राणां सहायं कृतवन्तः, सः विजयस्य विषये आशावादी आसीत्। सः आशा कृतवान् यत् विजयः तस्य पक्षे भविष्यति, परन्तु युद्धक्षेत्रस्य दृश्यस्य वर्णनं कृत्वा सञ्जयः राजानाम् अवदत्, त्वं स्वविजयस्य विषये चिन्तयासि, किन्तु अहम् अस्मि यत्र कृष्णार्जुनौ तत्र सर्वं जगत् तत्रैव विजयः भविष्यति। सः प्रत्यक्षतया पुष्टि कृतवान् यत् धृतराष्ट्रः स्वपक्षे विजयस्य आशां न कर्तव्यः। अर्जुन पक्षे विजयः निश्चितः, यतः यस्मिन् श्रीकृष्णः अस्ति। श्रीकृष्णस्य अर्जुनस्य सारथी पदस्य स्वीकारः महिमा प्रदर्शनम् आसीत्। कृष्णः सर्वमहिमा पूर्णः अस्ति। त्यागस्य तेषु अन्यतमः। एतादृशस्य वैराग्यस्य अनेकानि उदाहरणानि सन्ति, यतः कृष्णः अपि त्यागस्य देवः अस्ति। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रजः। श्रीमद्भगवद्गीतायाः क्रमः धर्मनीति परमविधि अन्ये सर्वा विधि शुद्धि करणीयाः भवेयुः। अस्य पद्धत्या च करणं भवन्ति।
परंतु गीताया अंतिमः क्रमः सर्वनीति धर्मस्य सारः एव कृष्णं वा शरणं कुर्वन्तु समर्पणम्। अयम् 18 अध्यायस्य सारांशः। गीतातः वयम् अवगन्तुं शक्नुमः यत् ज्ञानेन ध्यानेन च आत्मसाक्षात्कारः विधि, किन्तु कृष्णसमर्पणं परमं सिद्धिः। अतः स्वकल्याणम् इच्छन्तीनां स्त्री पुरुषाणां कृते अर्जुनम् आदर्शं मत्वा अर्जुनादि दिव्य गुणं प्राप्य भक्त्या गीतायाः ध्यानम् अध्ययनं च समुचितया तत्परितापूर्वकम् ईश्वरस्य आदेशानुसारं साधनेषु प्रवर्तनं युक्तम्। पूर्णमिदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। धन्यवादः भगिनी। नमो नमः। महोदयाय कोटिशः धन्यवादाः। गीता अध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्म कृतानि च। एतस्मात् परम् अहं लखनौ जनपदात् नीतू आचार्यां महोदयां निवेदयामि। महोदया कृपया भवती अत्र आगत्य स्वस्य विचारान् प्रस्तुत गीतायाः उपरि स्वस्य विचारान् प्रस्तुत। हरि ओम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः तन्वन्ति दिव्यैस्तवे वेदैः साङ्गपदक्रमोपनिषदे गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यशान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं वन्दे जगद्गुरुं। सर्वेभ्यो नमो नमः। गीता सुगीता कर्तव्या इत्यस्मिन् कार्यक्रमे अहं नीतू लक्ष्मणपुरतः सर्वेषाम् अभिनन्दनं करोमि। श्रीमद्भगवद्गीता महाभारतस्य भीष्मपर्वणः उद्धृता। गीतायाम् 18 अध्यायाः सन्ति। 18 द्वितीयाध्यायस्य नाम अस्ति सांख्ययोगः। सांख्ययोगस्य नाम सांख्ययोगः एव किमर्थम् इति प्रश्नः आयाति। सांख्य शब्दः सम उपसर्ग पूर्वक ख्या प्रकथने धातुना अंग प्रत्ययम् अनन्तरं ताक् प्रत्ययं कृत्वा संख्या शब्दः निष्पन्नः। पुनः अण प्रत्ययं योज्य सांख्य इत्युक्ते गणनया ज्ञातुं योग्यः इति सांख्यः। गणनया किं ज्ञातुं योग्यः इति प्रश्नापि आयाति। गणनयाः प्रकृतिः पुरुषः तत्त्वानां गणना भवति। प्रकृति जड़ भवति, पुरुष चैतन्य स्वरूपं भवति। अत्र सांख्य योगे आत्मा सत् एवं शरीरम् असत् इत्यस्मिन् उपरि विस्तार पूर्वकं वर्णनं वर्तते। द्वितीयाध्यायस्य प्रारम्भः यदा उभयोः सेनयोः मध्ये रथे उपविष्टः अर्जुनः स्वजनं दृष्टवान् तदा स मोहविक्षिप्तः अभवत्। तस्य बुद्धिः सम्यक् असम्यक् च निर्णयं कर्तुं न शक्नोति स्म। एतादृशे परिस्थितौ सः स्वं श्रीकृष्णस्य शिष्यत्वं स्वीकृतवान्।
स च स्वहिताय मार्गं पृष्टवान्। ततः श्रीकृष्ण तस्य वास्तविक कल्याणार्थं श्रीमद्भगवद्गीताम् उपदेशम् उपदिशति। तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः। श्री कृष्णः वदति यत् अहं शरीरं न आत्मास्मि। भगवान् श्री कृष्णः एतत् विषये बहु विस्तारपूर्वकम् उपदिशति। आत्मा शरीरं च परस्परं सर्वथा पृथक् भवति। यस्य जन्म मृत्युं नयति तस्य नाम शरीरः। आत्मनः न तु जन्मं नयति न मृत्यु। सः सर्वदा एवमेव तिष्ठति। न कश्चित् तं मारयितुं शक्नोति। एकस्य शरीरस्य विनाशे आत्मा अन्यं शरीरं गृह्णाति। यथा वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। अतएव हे अर्जुन, आत्मना तत्स्वरूपं विवेकपूर्वकं ज्ञात्वा स्वस्य कर्तव्यपालनं करोतु। अग्रे श्रीकृष्णः कर्तव्यपालनं निष्काम कर्म बुद्धियोगं च महत्वपूर्णं विषयम् उपदिशति। सुख दुःखे समीकृत्वा लाभालाभौ जयाजयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। यावत् मनुष्ये भोगानाम् आसक्तिः भवति तावत् पर्यन्तं तस्य बुद्धिः अपि अस्थिरः भवति एवं ईश्वरेण सह सम्बन्धः न भवति। मनुष्यस्य केवलं कार्यं कर्तुम् एव अधिकारः भवति। अतः परिणामं त्यक्त्वा कार्यं समतापूर्वकं कुर्यात्। अग्रे स्थिर बुद्धि विषये श्रीकृष्णः उपदिष्टवान्। प्रजहाति यदा कामान् सर्वान् पार्थ्यमनोगतान् आत्मन्नेवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते। अस्तु, नमो नमः महोदय। नैकाः धन्यवादाः महोदयाय। अधुना अस्मिन् कार्यक्रमे श्रूयन्ते प्रतिफलम् अस्माकं मार्गदर्शनं कुर्वाणः योजना प्रबन्धने सदैव निरतम् अस्याः गृहे गृहे संस्कृतम् इति योजना समन्वयक रूपेण कार्यरतः श्रीमन्तम् अनिल गौतम महाभागं निवेदयामि आकारयामि च यत् महोदय भवान् अत्र आगत्य स्व आशीर्वचनेन समभ्यं प्रेरयन्तु। हरि ओम, नमो नमः। ध्वनि आयाति? अहं बहिः अस्मि, अतः वीडियो ऑन कर्तुम् असमर्थः अस्मि। वन्दे संस्कृत मातरम्। सभायाम् अस्यां सभा समागताः अस्माकं प्रशिक्षण प्रमुखाः श्रीमान धीरज महोदयाः, समन्विकाः सुश्री राधा महोदयाः, समन्वयकाः श्रीमान दिव्यरंजन महोदयाः तथा अन्ये सर्वे विज्ञ प्रशिक्षकाः ऑनलाइन ऑफलाइन च भवतां सर्वेषां कृते स्वागतम् अभिभिनस्मि। मम विषयः अस्ति श्रीमद्भगवद्गीतायां सामाजिक मूल्यानि। विश्वस्मिन् समाजस्य मूल्याङ्कनं विविधेषु अभिप्रेरणासु साध्यरूपं वर्तते। साध्यरूपं सफलतां तावदेव प्राप्नोति यावत्
सम्यक् अर्थेषु साधनस्य प्रयोगः उद्देश्ययुक्तं स्यात्। इदं चैतन्यतायाः इति वृत्तं भवति। यतोहि सृष्टेः परिक्रमस्य परिसीम्नि मानव प्रजातिः सर्वाधिकं बुद्धियुक्तेन सह सामाजिक सामर्थ्यात् अभीप्सितः। अतः चैतन्यता अपि मानवेषु तिरोहितः दृश्यते। परञ्च कस्मचित् पूर्णरूपेण कस्मचित् आंशिक रूपेण परिलक्ष्यते। येन प्रकारेण रसेषु स्थायी भावः परिस्थितिजन्य अवस्थां प्राप्य पूर्णरसस्य अभिव्यञ्जनां भवति, तेनैव प्रकारेण अनुकूल परिस्थितिं प्राप्य चैतन्यता अपि पूर्णतां प्राप्नोति। या राजनैतिक, नैतिक, सांस्कृतिक, आध्यात्मिक, सामाजिक अवस्थासु आश्रितः भवति। एतासु अवस्थासु सामाजिकता मानवं विशेष रूपेण उद्भूय चैतन्यतां प्रवाहयति। यदा व्यक्तिः किं कर्तव्य विमूढ इति अवस्थायां तिष्ठति तर्हि समाजस्य उपागमस्य महती भूमिका भवति। समाजस्य रचना महापुरुषैः विरचिता अस्ति। एते महापुरुषाः स्वीयैः उपदेशैः कथाभिः रचनाभिः समाजस्य कर्तव्यानाम् उद्बोधनम् अकुर्वन्। अथ च सत्यपथ अनुगामेः हेतुः उत्प्रेरिकाः अभवन्। एतासाम् उपदेशानां संकलनं पुस्तकस्य रूपं धृत्वा चिरकालपर्यन्तं मानवस्य ज्ञानज्योतिः भवति। यथा बाइबिल, पुराण, त्रिपिटक, गुरुग्रंथ इत्यादयः। तत्र श्रीमद् कृष्णद्वैपायन वेदव्यासेन विरचिता श्रीमद्भगवद्गीता विश्वस्मिन् अद्वितीयो ग्रन्थः विराजते। यः समये समये अस्मभ्यं सत्यपन्थानः भवति एवं च समाजे चैतन्यतायाः ज्ञानं परिपूर्य सामाजिक मूल्यान् वर्धयति। यस्मिन् भगवत् श्रीकृष्णस्य उपदेशः सर्वश्रेष्ठः दृश्यते। कथ्यते यत् गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य गुणपद्मा विनिसृता सर्वोपनिषदो गावो दोग्धा गोपाल नंदनः पार्थो वत्सः सुधीर भोक्ता दुग्धं गीतामृतं महत्। वस्तुतः सामाजिक मूल्यानाम् आधारः विविधाः उपागमाः सन्ति, यथा शिक्षा, नैतिकता, धार्मिकता, आध्यात्मिकता इत्यादयः। एतेषां मनसि अन्तर्ध्यानान्तरं सामाजिक चैतन्यता वर्धते एव। गीता महाभारतस्य भीष्मपर्वणः 25तमम् अध्यायतः 42तमम् अध्यायपर्यन्तम् 18 अध्यायेषु संकलिता। स्वयं भगवान श्री कृष्णेन नित्य पार्षद प्रिय अर्जुनम् अभिलक्ष्य मानवस्य कल्याणार्थं साररूपेण उपदिष्टम्, यस्मिन् ज्ञान, कर्म, योग, भक्ति इत्यादयः प्रमुख विषयाः समाविष्टाः। ज्ञान मानवाः जीवने समाचर्य आधुनिक युगे सामाजिक शिखरं प्राप्नोति। ज्ञान विषये श्रीकृष्णेन उक्तं तेषां ज्ञानी नित्ययुक्त एक भक्तिर्विशिष्यते प्रियो हि ज्ञानिनो अत्यर्थं महं स च मम प्रियः। भगवान श्री कृष्ण अर्जुनम ज्ञान विषय उपदिशत यत् यः भौतिकतां परित्यज्य पूर्ण मनोयोगेन सर्वदा सर्वदा तत्त्वस्वरूपम् ईश्वरं मनसि निधाय तथा च नित्ययुक्तं भूत्वा भगवत् भक्तिं सम्पादयति सः मम कृते उत्तमः प्रियः च। तात्पर्यम् अस्ति यत् दैव ज्ञानी यः ईश्वरं तत्त्वस्वरूपं नाम विज्ञानस्य चक्षुषा पश्यति, अतः विज्ञपुरुषः समाजे श्रेष्ठतमं प्रतिष्ठां प्राप्नोति तथा च सुसभ्य समाजस्य
रचनायां तस्य विशेष रूपेण योगदानं भवति। ईश्वरस्य तात्विक स्वरूपं स्वयमेव प्रेम स्वरूपं वर्तते। येन ज्ञानं प्राप्य समाजे चैतन्यतां प्रसारयितुं शक्यते। अग्रे श्रीकृष्णेन उपदिष्टं यत् बहूनां जन्मानमन्ते ज्ञानवन्मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुरदुर्लभः। नाम यस्मिन् युगे मानवः ईश्वरस्य वैज्ञानिक स्वरूपे सञ्चरति तर्हि सः समाजे मोक्षस्य समत्वरूपं प्रतिष्ठां प्राप्नोति। दैव अन्येषां प्रेरणादाता भवति। तस्य पुनर्जन्मं न भवति, अपितु तं प्रति श्रद्धां परिव्याप्य समाजस्य नवनिर्माणं भवति। योग विषये श्रीकृष्णेन उक्तं तपस्विभ्यो अधिक योगी ज्ञानिभ्यो अपि मितो अधिकः कर्मभ्यश्च अधिको योगी तस्मात् योगी भव अर्जुन। योगी तपस्विषु श्रेष्ठो वर्तते, शास्त्रं ज्ञानेषु श्रेष्ठो मन्यते, तथा च सकाम कर्मसु योगी श्रेष्ठः भवति। अतः हे अर्जुन, त्वं योगी भव, येन समाजे चेतनायाः सञ्चारः भविष्यति। मानवः ईश्वरं मनसि निधाय स्वस्य दैनिक क्रियाकलापं सम्पादयति, सैव भक्ति स्वरूपं वर्तते। यथा भक्त्या तो अन्यना शक्य अहम् एव विधो अर्जुनं ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। श्री भगवान कथयति यत् हे अर्जुन, अनन्य भक्तिः यस्मिन् भवति तस्य कृते अत्यंत सौविध्य रूपेण सर्वत्र उपस्थितो अस्मि। मम सदृश तत्त्वं ज्ञातुं विलम्बः न भवति। वस्तुतः समाजे मानवेषु परस्परम् अन्यान्य भक्तिः भवेत्, येन समाजः सर्वदा दोषरहितं स्यात्। एतदेव समाजस्य पराकाष्ठा भवति। श्रीकृष्णः कर्म विषये वदति अश्रद्धानः पुरुषा धर्मस्य परन्तप अप्राप्य माम निवर्तन्ते मृत्यु संसार वर्तमनि। श्री भगवान अर्जुनम् उपदिशति यत् यस्य धर्मे श्रद्धा नास्ति सः मृत्यु रूप संसार चक्रे परिभ्रमति। अतः समाजस्य मूल्यं धर्म आधारितो वर्तते। धर्मः कर्तव्यं शिक्षयति, येन मानवेन सह समाजः अपि महान्तः भवति। वस्तुतः गीता एतादृशी औषधिः अस्ति, येन अनन्तकालपर्यन्तं लाभः भवति। अतः वयं सर्वे गीतायाः औषधि अमृतं प्राप्य स्वस्य जीवने दैनिक क्रियाकलापं वयं सर्वे सम्पादयामः। नमो नमः, धन्यवादः। महाजनस्य संपर्कः तस्य न उन्नतिकारकः पद्मपत्र स्थितं तोयं धत्ते मुक्ता पलाश्रयम्। कोटिशः धन्यवादाः महोदयाय। अतः परं कार्यक्रमस्य अग्रिमायां पङ्क्त्याम् अस्मभ्यं सर्वदा प्रेरणाप्रदात्रीम् उत्तरप्रदेश संस्कृत संस्थाने ऑनलाइन प्रशिक्षण समन्वयिकारूपेण कार्यरता आदरणीया राधा शर्मा महोदया उपस्थिताः सन्ति। अहं तां महोदयां प्रार्थयामि, विनिवेदयामि यत् महोदया कृपया भवती अत्र आगत्य स्वदिक्निर्देशैः अस्मान् सर्वान् अनुगृह्णन्तु। हरि ओम, नमस्काराः सर्वेभ्यः। ध्वनिः श्रूयते? आं महोदय। आम्।
कथित वद समागत तावदग्रे नेतुं शक्यते। अग्रे चलाने दो। साम्प्रतम् अधिसत्रं विराजन्ते नित्यं निरन्तरं संस्कृतसमुपासनः उत्तर प्रदेश संस्कृत संस्थानम् ऑनलाइन प्रशिक्षण समन्वय रूपेण कार्यं कुर्वाणः श्रीमन्तं विद्यारण्यः सार्धं प्रकटयामि यत् महोदय भवान् स्ववाक्पतिः उद्बोधयन्तु प्रबोधयन्तु च। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सर्वलोकैकनाथम्। अत्र उपस्थिताः समेपि आदरणीयाः समन्वयकाः अथ च अत्र उपस्थिता समेपि श्रद्धेयाः प्रशिक्षकाः। अद्य अस्माकं विषयः अस्ति गीता सुगीता कर्तव्या। प्रथमं तु विषयं चर्चयामश्चेत् या गीता अस्ति सा सुगीता कथं भविष्यति, कथं भवितुम् अर्हति। केवलं गायनमाध्यमेन वा गीतायाः पठनमाध्यमेन वा कथम इयं गीता सुगीता भवितुम् अर्हति। यदा वयं गीतायां निर्दिष्टान् उपदेशान् आत्मसात् करिष्यामः तदा इयं गीता सुगीता भवितुम् अर्हति। अतः तत्र प्रथमं तु आवश्यकं गीतायाः विषयान् वयं जानीमः, पुनश्च तान् विषयान् आचरितुं किम् अस्माभिः करणीयं, कः मार्गः अनुसर्तव्यः तत् जानीमश्चेत् वयं गीतां सुगीतां कर्तुं शक्नुमः। यद्यपि गीतायाम् अहं मन्ये यथा शास्त्रेषु अस्ति सर्वज्ञानमयो हि सः वेदं प्रति, परम अहं तो गीतां प्रति अपि वदामि सर्वज्ञानमयो हि सा। यद्यपि ज्ञानस्य अभावः तत्र नास्ति, पुनरपि अहम् अद्य केवलं प्रथमम् अस्ति भक्ति। यदि कश्चित् मनुष्यः भक्तिं कर्तुम् इच्छति तर्हि तस्य प्रथमं सोपानं किं भवेत्, सः प्रथमं मनसि किं विचारयेत्, के विचाराः तस्य मनसि
भवेयुः तस्य आत्मा कीदृशी भवेत्। प्रथममस्ति यदि भक्तिं कर्तुम् इच्छति चेत् समर्पणम् आवश्यकम्। समर्पणं कथं? यथा संसारे वयं पश्यामः कश्चित् सेवकः अस्ति, स्वामिनं प्रति आत्मानं समर्पयति, तथैव अस्माकं समर्पणम् ईश्वरं प्रति तथैव भवेत्। यथा संसारे वयं यानि कर्माणि कुर्मः तानि कर्माणि दृष्ट्वा अस्माकं प्रभु यः भवति, स्वामी यः भवति, सः अस्मभ्यं फलं ददाति, पारितोषिकं ददाति, वेतनं वा ददाति। तथैव सः ईश्वरः अस्माकं कर्माणि दृष्ट्वा एव अस्मभ्यं फलं प्रयच्छति। परम् अयं स्वामी तु केवलम् अस्मत्पुरतः तिष्ठति, परं सः स्वामी अस्मत्पुरतः अपि अस्मत् अन्तः अपि अस्माकं कर्माणि अपि पश्यति, अस्माकं विचारान् अपि जानाति। अतः यथा गीतामपि उक्तमस्ति कि बहिरन्तस्य भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद् अविज्ञेयं दूरस्थं चान्तिके च तत्। अतः बहिः अपि अस्ति, अन्तः अपि अस्ति। अतः अस्माभिः सदैव कर्माणि स्वामिनं मनसि निधाय एव अस्माभिः करणीयम्। अस्माकं जीवनमेव तदेव साफल्यम् अस्ति, जीवनस्य साफल्यं तदेव अस्ति यदा वयं सततं कर्माणि कुर्मः। वेदं यदि अनुसरामश्चेत् वेदेपि अस्ति कि कुर्वन्नेवेह कर्माणि जीवेत्, कि कर्माणि कुर्वन् एव मनुष्यः जीवितुम् इच्छां कुर्यात्। यदि सः कर्माणि न करोति तर्हि जीवनस्य वा जीवितुम् इच्छा न कुर्यात्। परम् अत्र अयं प्रश्नः कि कर्माणि तु मनुष्येण कर्तव्यानि, परं कीदृशानि तानि कर्माणि स्युः। पुनः गीतां यदि पश्यामश्चेत् ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः, अर्थात ये अव्यक्त रूपेण भगवतः भक्तिं कुर्वन्ति ते अपि मच्छकाशं प्राप्नुवन्ति, यतोहि ते सर्वभूतहिते संलग्नाः सन्ति, अस्मिन्नेव ते रमन्ते। अर्थात एतादृशानि कर्माणि यानि सर्वभूत हिताय भवेयुः। यदि तादृशानि कर्माणि वयं कुर्मः चेदेव वयम् ईश्वरानुगुणं वा स्वामिनः अनुगुणं कर्माणि कुर्मः इति अस्माकं विचारः भवेत्। पुनः अस्ति अत्र पुनः प्रश्नः, कर्माणि सर्वहितकराणि कर्माणि तो वयं करिष्यामः, परं ज्ञानं तु स्यात् कि सर्वहितकराणि कर्माणि कानि, तानि अस्माकं जीवनस्य अङ्गानि कथं भवेयुः। यदि एतत् ज्ञानं नास्ति तर्हि वयं कथं वा कर्माणि कुर्मः। किं केवलं भक्ति साधना मंत्रोपासना जपः तदैव कर्म करणीयं वा। यदि केवलं तदेव कुर्मः तदपि अस्माकं जीवनं सार्थकं तु न भजते तेन माध्यमेन, तर्हि कानि कर्माणि। पुनः अस्ति मे व्रतम् आचरतु। व्रतं कथं? अस्माकं वर्णाः सन्ति, ब्राह्मणत्वेन क्षत्रियत्वेन वैश्यत्वेन तत्र व्रतं कुर्वन्ति। ब्राह्मणव्रतम् आचरति चेत् ज्ञानेन अज्ञानस्य नाशं करोति। तत्रैव यदि क्षत्रियव्रतम् आचरति चेत् न्यायेन अन्यायस्य नाशं करोति। तत्रैव धनेन दारिद्र्यस्य नाशः अपि कर्तुं शक्यते। पुनः अतएव उक्तं कि यानि अपि कर्माणि भवेयुः एकं व्रतं मनसि निधाय अस्माभिः कर्माणि करणीयानि। केवलं व्रतं यदस्ति अग्निस्वरूपं व्रतमेव व्रतं नास्ति। गीतामेव भगवान् वदति न निरग्निः न चाक्रियः। केवलं प्रतीकात्मक या अग्नि अस्ति, मंत्रोच्चारणम् अस्ति, अग्निहोत्रम् अस्ति, तदेव पर्याप्तं नास्ति। पुनः किमस्ति, यदि मनुष्यः क्रियाहीनः अस्ति
तर्हि केवलं मन्त्रोच्चारणेन अग्निहोत्रेण न किमपि भवितुम्। कश्चित् शूद्रः अस्ति, कश्चित् शूद्रत्वव्रतम् आचरति चेत् सोऽपि परमां गतिं प्राप्तुं शक्नोति। कथं प्राप्तुं शक्नोति? भाई यह शूद्र अस्ति, सः अग्निहोतारं सेवते। यदि शूद्रः अग्निहोतारं सेवते चेत् सः स्वकर्तव्यस्य पालनं करोति, स्वव्रतस्य निष्ठया पालनं करोति। तेन माध्यमेन एतेन व्रतेन सः नूनमेव परमां गतिं प्राप्तुं शक्नोति। अतः मनुष्येण कमपि एकं व्रतं निश्चित्य तदनुरूपं कार्याणि करणीयानि। मनुष्येण यत् कर्म निश्चितं तदेव कर्म किं न स्वकर्म इति कथ्यते। तदेव स्वकर्म एव ईश्वरभक्त्याः एकमात्रं साधनम् अस्ति। निरुक्तेऽपि अस्ति वर्णो वृणोतेः। मनुष्यः सम्प्रति स्ववर्णोचितं कर्माणि कुर्यात्। गीतायाम् एतदपि उक्तमस्ति यत् यदि मनुष्यः स्ववर्णोचितानि कर्माणि न जानाति चेत् सः एतत् ज्ञातुं प्रयासं कुर्यात्, प्रयत्नः करणीयः। तेन कथं? प्रणिपातेन, परिप्रश्नेन, सेवया एतत् ज्ञानं सः प्राप्नुयात्। कथमपि सः ज्ञानं यदा प्राप्नोति तदैव पुनः स्वकर्माणि सः आचरिष्यति। तत्रैव श्रीकृष्ण वदति चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्धि अकर्तारम् अव्ययम्। अत्रैव श्रीकृष्णः उक्तवान् कि चातुर्वर्णं मया सृष्टं, चत्वारपि वर्णा मया एव सृष्टा, मया एव रचिता। गुणकर्म विभागशः, कर्मानुसारं मया चत्वारपि वर्णाः सृष्टाः। अग्रे तस्य कर्तारमपि मां विद्धि अकर्तारम् अव्ययम्। परं मया सृष्टा पुनरपि अहमस्य कर्ता न अस्मि। अत्र किमस्ति? गीतायां श्रीकृष्णस्य विनम्रता दृश्यते। एवमपि कथितुं शक्नुमः अत्रैव विनम्रतायाः ज्ञानं वयं प्राप्नुमः अनेन। किमर्थमेवं ब्रवीति कि अहं मया एव सृष्टा परम् अस्य कर्ता अहं नास्मि। किमर्थं नास्ति? यतोहि पूर्वमेव वेदेषु पुरुषसूक्ते एते वर्णाः सृष्टाः, एते वर्णाः निगदिताः, अतः अहमस्य कर्ता नास्मि। अत्र स्वामिनं पुरतः सेवकत्वेन स्वकर्मकरणं नास्ति अति सरलम्। यतोहि स्वामी यदि भवतां पुरतः अस्ति तो सेवकः सारल्येन कार्याणि कर्तुं न शक्नोति। किञ्चिदपि अशुद्धिः भवति चेत् स्वामी तदेव प्रताडयति। पुनः कथं कर्तुं शक्यते? तत्रैव श्रीकृष्णः ब्रवीति कि प्रप्रथमं तु आसुरी भावनाभिः अभिभूतः लोकः सर्वभूतहिते प्रवृत्तः न भवति। कश्चित् मननशीलः मनुष्य एव एतं पथम् अनुसरति, परन्तु सोऽपि मननं यावत् एव तिष्ठति। अर्थात् सहस्रेषु वा लक्षेषु कोटिषु कश्चित् एकार्धः वा केचन एव भवन्ति ये मननशीलाः मनुष्याः। पुनः सः यः मननशीलः सः अस्मिन् जन्मनि केवलं मननं यावदेव तिष्ठति। पुनः मननशीलेषु सहस्रेषु वा लक्षेषु कश्चित् एकार्थ एव यत्नं कृत्वा सिद्ध्या पूर्णतया तत्त्वज्ञानं प्राप्नोति। गीतायामेव श्रीकृष्णः ब्रवीति कि मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः। पुनः अत्र प्रश्नः अत्रैव उक्तं कि पूर्वं तु उक्तं कि समर्पणं भवेत्, मननं भवेत्, चिन्तनं भवेत्। अधुना यत्नः करणीयः। मननात् परं यत्नः। पुनः यत्नः कीदृशः? वदति कि अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। वै अभ्यासः करणीयः। न अभ्यासः वै कियत् समयः कियत् कालः
तदा पर्यन्तम् अस्माभिः अभ्यासः करणीयः। पुनः श्रीकृष्ण ब्रवीति तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहम्, अर्थात यह निरन्तरम् अहर्निशम् अभ्यासं करोति तस्यैव योगक्षेमम् अहं चिन्तयामि। केवलं सामान्यतया एकार्धहोरा वा यह अभ्यासं करोति कि साप्ताहिकम् एकं दिनम् अभ्यासं करोति, मासे वा एकं दिनम् अभ्यासं करोति। यथा वानरस्य कथा श्रुता अस्ति न अस्माभिः कि वानरः गतवान् वृक्षारोपणाय, तत्र बीजम् आरोपितवान्। किञ्चित् विलम्बे गत्वा पुनः पश्यति वृक्षः न जातः, पुनः एकहोरानन्तरं गत्वा पश्यति वृक्षः न जातः। तो अनेन प्रकारेण वृक्षः न भवति, न तु फलं प्राप्यते। अतः सततम् अहर्निशम् अभ्यासम् अस्माभिः करणीयम्, तदैव योगक्षेमं सः चिन्तयति। यदि सततम् अभ्यासः नास्ति चेत् योगक्षेमं सोऽपि न चिन्तयति। पुनः वै सिद्धिरपि तत्क्षणं न प्राप्नोति। पुनः सिद्धि यदि तत्क्षणं न प्राप्नोति, पुनः कदा प्राप्यते, कदा प्राप्नोति सिद्धि? तत् स्वयं योग संसिद्ध कालेनात्मनि विन्दति। कि सत्यं ज्ञानं योग साधनया, यत् सत्यं ज्ञानम् अस्ति तत् योग साधनया समये आगते सति सेवकः स्वयं प्राप्नोति। यदा समयः आगच्छति, फलस्य समयः आगच्छति, तदैव सेवकः स्वयं प्राप्नोति। यथा अस्ति न सम्प्रति अस्माकं यदा पारितोषिकस्य समयः आगच्छति, वेतनस्य समयः आगच्छति, तदा स्वामी स्वयं प्रेषयति। तत्र अस्मदनुगुणं स्वामी अस्मभ्यं फलं न प्रेषयति। 28 दिनाङ्के 30 दिनाङ्के वा यदि अहम् इच्छामि मह्यं मम वेतनं लभेत्, स्वामी न प्रेषयति। तस्य कालः अस्ति 10 दिनाङ्के वा 12 दिनाङ्के वा 15 दिनाङ्के वा, यदा समयः भवति तदा स्वामी फलं प्रयच्छति। तथैव अस्ति कि योग साधनया सिद्धि स्वयं समय आगते सति प्राप्यते। वै पुनः समयः कियत्? 5 यावत् अहम् अभ्यासं कृतवान् वा 1 मासं यावत् अभ्यासं कृतवान्, 1 वर्षं यावत् अभ्यासं कृतवान्, कियान् समयः फलं कदा प्राप्स्यामः वयम्? तदेव इति अनेक जन्म संसिद्ध ततो याति परम गतिम्, परां गतिम्, अर्थात जन्म जन्मांतरं यावत् साधनां कुर्वन् पुरुषः सिद्धः भूत्वा परमां गतिं प्राप्नोति। अत्र वर्षस्य वा मासस्य वा सप्ताहस्य चर्चा एव नास्ति। जन्म जन्मांतरं यावत् साधनां कुर्वन् बहुषु योनिषु विचरन् यम आत्मा अंतिमे गत्वा साक्षात् स्वां परमां गतिं स्वं लक्ष्यं प्राप्नोति। अतएव भक्ति मार्गः न तावत् सरलः। यदि वयं परमां गतिं प्राप्तुम् इच्छामः, आत्मनः यत् अन्तिमं स्थानम् अस्ति, अन्तिमं लक्ष्यम् अस्ति कि आत्मनः परमात्मना सह मेलनम्, एतां परमां गतिं यदि वयं प्राप्तुम् इच्छामः तर्हि कठिनं परिश्रमं, कठिना साधना अस्माभिः, कठिनः अभ्यासः अस्माभिः करणीयः भविष्यति। तदेव एतं मार्गं वयं प्राप्तुं शक्नुमः। अतः अस्माभिः नूनमेव एतादृशान् गीतोपदेशान् पठित्वा ज्ञात्वा पुनः तस्य मार्गं च ज्ञात्वा स्वजीवने तं पथम् अनुसरामश्चेत् कदाचित् जन्म जन्मान्तरान्ते वयं तां गतिं तं पदं प्राप्तुं शक्नुमः। एतावत् उक्त्वा स्वां विरमामि। धन्यवादः। साधूनाम् इकुरु आर्याय दोषादः। अतः परं कारिकस्य अग्नायां पङ्क्त्याम् अस्मभ्यं सर्वदा प्रेरणा प्रदात्री उत्तरप्रदेश संस्कृत संस्थाने ऑनलाइन प्रशिक्षण समन्वयिका रूपेण कार्यरता
आदरणीय राधा शर्मा महोदयां अत्र अस्ति अहं ताभ्यां नमस्ते ओम श्री परमात्मने नमः। नमस्कारः सर्वेभ्यः, धन्यवादः शालिका महोदयाय। गीतायां प्रथमोऽध्यायः विषादयोगः वर्तते। अत्र किञ्चित् अहं वच्मि। मोहात् ज्ञानाश्च उत्पन्न विषादस्य कारणेन अर्जुनो ब्रूते यत् न योत्स्य इत्येतादृशम् औचित्य उपस्थापति तेन भगवान् यत् तत्त्वज्ञानम् उपदिशति यस्य समापनम् 18 अध्याये जायते। यन्नाम मोक्ष संन्यास योगः। गीता प्रभावेन विषादेन ग्रस्त साधकः मोक्ष संन्यास योगः नाम मोक्ष काम परः स्थितः जायते। गीता नाम सा संजीविनी यस्याः सेवनेन साधकः मोहरूपी मूर्छायाः मुक्तः उल्लसितः सन इष्ट निर्देशानुसारं स्वधर्मे युगधर्मे च पूर्ण तत्परतया प्रवृत्तः जायते। नेशः किंचमत्कारः साधना जगतः एका सहस्वाभाविक प्रक्रिया वर्तते। ब्रह्म विद्या सनातनी सर्वहितकारी ज्ञान धारा च उपनिषदः अनुभूति जन्यं ज्ञानम्। योग शास्त्रानुसारं यत् कुशलतया व्यवहारे अभ्यासे च आनीयते तद् योगः सः योगः। योगः कर्मसु कौशलम्। समयानुसारं भगवच्चेतना ब्रह्म विद्या योगानुरूपं प्रवाहोत्पादिका युग साधकः साधना कौशल द्वारा तदंगीकरोति। अनुपम लाभं श्रेयः सौभाग्यं च प्राप्नोति। महाभारते भीष्म पर्वे कथितं यत् सर्वशास्त्रमयी गीता, परन्तु एतावदेव यथेष्टं न, यतः संपूर्णं शास्त्राणाम् उत्पत्तिः वेदेभ्यः वेदानां प्राकट्यं भगवतः ब्रह्मणो मुखात्। ब्रह्मा तावत् भगवतो नाभिकमलात् उत्पन्नः। अनेन प्रकारेण शास्त्राणां भगवतश्च मध्ये अत्यधिका दूरी जाता। किन्तु गीता तु स्वयं भगवतः मुख कमलानि श्रिता, अतः एव सा शास्त्रेभ्यः अधिका मान्यते। अस्य पुष्टये स्वयं वेदव्यासस्य कथनं द्रष्टव्यम्। गीता सुगीता कर्तव्या किम् अन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनीः श्रिता। एतन्नाम गीतायाः एव सम्यक् प्रकारेण श्रवणं, कीर्तनं, पठनं, पाठनं, चिन्तनं, धारणं च करणीयम् एव। अन्येषां शास्त्राणां संग्रहः अपेक्षितः, यतः सा स्वयं पद्मनाभस्य भगवतः साक्षात् मुखकमलान्निष्ठा। एतत् अतिरिच्य भगवान् गीतायां मुक्तकण्ठात् घोषितः यत् यदि कश्चित् गीतारूपाम् आज्ञां पालयिष्यति सः निस्सन्देहः मुक्त भविष्यति। यः मनुष्यः अस्य उपदेशानुसारं स्वजीवनं निर्माता एतत्रभस्य भक्तेभ्यो धारयति, तदर्थं तु भगवान् कथयति यत् सः मह्यम् अत्यधिकः प्रियः। भगवान् स्वयभक्तानाम् अधीनः भवति। सारांशरूपेण वयं वक्तुं शक्नुमः, एषः यद्गीता भगवत् वाणी हृदयं तत् वाङ्मयी मूर्तिः च
यस्य हृदये वाण्यां शरीरे समस्त इन्द्रियेषु क्रियासु च गीता व्याप्ता जाता सः पुरुषः साक्षात् गीता मूर्तिः। तस्य दर्शनेन स्पर्शेन भाषणेन चिन्तनेन च अपरे मनुष्याः परं पवित्रत्वं लभन्ते। डिसेम्बर् मासीय 12 दिनाङ्के गीता जयन्ती रूपेण आचरते। मान्यता एषा यत् यस्मिन् दिने योगीश्वरः श्रीकृष्णः अर्जुनाय गीता ज्ञानं दत्तवान्। तस्मिन् दिने मार्गशीर्षमासस्य शुक्लपक्षीया एकादशी आसीत्। अतः एव अस्मिन् दिने गीता जयन्ती रूपेण मन्यते। कथ्यते यत् अस्मिन् दिने भगवान् श्रीकृष्णः अर्जुनाय धर्मः कर्म च अवगन्तुम् उपदेशं दत्तवान्। गीतोपदेशे जीवनं धर्मानुसरणं कर्म महत्त्वं च बोधितम्। विदुषां कथनं यत् मनुष्येन स्वजीवनस्य समस्त समस्यानां निवारणं गीताज्ञानेन भवितुं शक्यते। वस्तुतः अस्मद्देशस्य सांस्कृतिक न्यासस्य परम्पराणां मूल आधारः श्रीमद्भगवद्गीता एव। अध्यात्मनः कर्मणः च महत्त्वं गीतायां महता विस्तारेण बोधितम्। केचन विद्वांसः श्रीमद्भगवद्गीतां वेदानां साररूपेण अद्य गृहे गृहे संस्कृतमिति योजनायाः शिक्षकैः गीता सुगीता कर्तव्या इति संगोष्ठी आयोजिता। तान् सुभाषैः अभिचिन्तयामि। पाण्डवानां कौरवाणां च युद्धधराः कुरुक्षेत्रं यत्र गीताज्ञानम् उदितम् अस्य महोत्सवस्य केन्द्रं भवति। यत्र अनेकैः कार्यक्रमैः सह विद्वत् संगोष्ठी अपि वर्तते। तथैव भवतानां सादरं धन्यवादः। इदम् उक्त्वा सोवानिं विरमामि। धन्यवादः। नमस्कारः। स्वकीयैः विचारैः उत्साहसञ्चारं कृतवत्यै समन्वयिका महोदयायै भूरिश्चः धन्यवादाः। संसारकटुवृक्षस्य द्वे फलानि अमृतोपमे सुभाषिता रसा स्वाता सङ्गति सुजनीजन। सत्यमेव अस्ति। अधुना आभासिक जगतः विचक्षणः प्रतिक्षणम् अस्मभ्यं प्रेरणादातारः उत्तर प्रदेश संस्कृत संस्थाने ऑनलाइन प्रशिक्षण समन्वयक रूपेण कार्यं कुर्वाणः श्रीमन्तः धीरज मैथाणी महाभागाः अत्र विराजिताः सन्ति। तान् महोदयान् अहं निवेदयामि यत् अस्माकं मार्गदर्शनम् उद्बोधनं विधीयताम् इति। ओम प्रपन्न पारिजाताय सोतवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जला गान्धारनीलोत्पला कालग्राहवतीव कृपेणमानी कर्णेन वेलाकुला। अश्वत्थामपि कर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवे रणनदी हे वर्तका केशवः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटम् नानाख्यानककेसरं हरिकथा सम्बोधना बोधितम्। लोके सज्जन सत्पतेरारापि पीयमानं मुदः भूयात् भारत पंकजं कलिमलप्रध्वंसिना श्रेयसे। पार्थाय प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना वन्दे महाभारतम्। अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्वेषणीं
नमोस्तुते व्यास विशाल बुद्धे वल्लारविंद यदपात्र नेत्र येन त्वया भारत तैल पूर्ण प्रज्वालितो ज्ञानमयः प्रदीपः प्रज्वालितो ज्ञानमयः प्रदीपः महाव्याकरणां बोधिमन्तमानसमन्दरम् कवयन्तं रामतीर्थतो हनुमन्तमुपास्महे। आभाषिक रूपेण उत्तर प्रदेश संस्कृत संस्थान द्वारा संचालितायाः गृहे गृहे संस्कृतम् इत्यस्याः योजनायाः शिक्षक बान्धवैः समायोजिते अस्मिन् गीता सुगीता कर्तव्येति कार्यक्रमे अत्र अधिमञ्चं समासीनाः आत्मीयाः समेपि समन्वयकाः संस्कृतानुरागरञ्जिताः गृहे गृहे संस्कृत योजनायाः शिक्षक बान्धवः अथ च आभाषिक रूपेण मध्यस्थ संस्कृत भाषा शिक्षण कक्षां ये सञ्चालयन्ति तादृशाः आत्मीय शिक्षक बान्धवाः अन्ये सर्वेपि गीतानुरागिणः सज्जनाः श्रीमद्भगवद्गीतायाः महात्म्यविषये किं तावत् वक्तुं शक्यते यत् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु स यः बुद्धेः परः स्थितः अस्ति तेन यद् उदितं तस्य विषये अस्मत् सदृशाः जनाः किं तत्र वक्तुं पारयेयुः। तथापि गुरुणां मुखात् यत् श्रुतं तत् किञ्चित् अत्र उपस्थापयितुं समीक्षे। श्रीमद्भगवद्गीतायाः महिमा अगाधः सीमा च विद्यते। गीता प्रस्थानत्रये प्रियं वैशिष्टं स्थानं तावत् भजते। मनुष्य मात्रं समुद्धर्तुं त्रयः राजमार्गाः शास्त्रीय राजमार्गाः तत्र प्रस्थानत्रयमिति उदाहृताः विद्यन्ते। एकः तत्र मार्गः विद्यते वैदिक मार्गः यत्र उपनिषदः सन्ति। अपरम् अस्ति दार्शनिकं प्रस्थानं ब्रह्मसूत्रम्। प्रथमं तत्र वैदिकं प्रस्थानम् उपनिषद, द्वितीयं दार्शनिकं प्रस्थानं ब्रह्मसूत्रम्, तृतीयं च स्मार्त प्रस्थानं तावत् श्रीमद्भगवद्गीता। वैदिके प्रस्थाने उपनिषत्सु अधिकारी एव तत्र तदाश्रयं तत्र समास कर्तुं शक्नोति। द्वितीयं यत् दार्शनिकं प्रस्थानं विद्यते ब्रह्मसूत्रमिति तत्र केवलं विद्वांसः एव तस्य आश्रयं स्वीकर्तुम् अर्हन्ति। तृतीयं यदि स्मार्त प्रस्थानम् अस्ति सर्वेषां कृते विद्यते। यतः तत्र वैदिके प्रस्थाने मन्त्राः सन्ति। यत्र एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। भगवत मुखान् निःसृता गीता अतः तत्र यदस्ति तदपि मंत्ररूपेण विद्यते। अतः यद् वैदिकं प्रस्थानमस्ति तत्रत्यं यद् मन्त्रत्वमस्ति तन्मन्त्रत्वं गीतायाः पद्येषु गीतायाः श्लोकेष्वपि विद्यते। द्वितीयं तत्र दार्शनिक प्रस्थाने सूत्राणि सन्ति। तो गीतायाः यानि पद्यानि सन्ति ये श्लोकाः सन्ति तत्र सारवत् विश्वतो मुखम् तेषु श्लोकेषु विद्यते। अतः तत्र सूत्रत्वमपि अस्ति मन्त्रत्वमपि अस्ति सूत्रत्वमपि अस्ति। अतः तत्र प्रस्थानत्वे अपि भगवता मुखपद्मात् विनिश्रिता एषा गीता प्रियं वैशिष्ट्यं तावत् भजते। गीता नाम कश्चन अलौकिकः विचित्रश्च ग्रन्थः।
यत्र साधकाय उपयुक्ता समग्र सामग्र्यः समुपलब्धः स भवतु कस्यचित् देशस्य, स भवतु कस्यचित् वेशस्य, स भवतु कस्यचित् सम्प्रदायस्य, कस्यचित् समुदायस्य, कस्यचित् आश्रमस्य च। कारणं गीता तत्र संप्रदाय विशेषतः न तु निन्दां करोति न प्रशंसा, प्रत्युत वास्तविकस्य तत्त्वस्य वर्णनं गीतायां विद्यते। तत्र धरायाः भगवतस्य संवादे गीतायाः महात्म्य प्रारम्भे धरा दूते यत् भगवन् परमेशान भक्तिरप्य विचारति प्रारब्धं भुञ्जमानस्य कथं भवति हे प्रभो, तदा भगवान् ब्रूते यत् प्रारब्धं भुञ्जमानो हि गीताभ्यासरतः सदा प्रमुक्तः स सुखी लोके कर्मणा नोपलभ्यते। अर्थात यह प्रारब्धं भुञ्जमानः मनुष्य विद्यते, यह सर्वदेव सुखे दुःखे च निपतितः पीडाम् अनुभवति, तादृशः मुक्तः सुखी लोके तत्र गीताभ्यास रतः सन् भवितुमर्हति। यत्र गीताया पुस्तकं यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि वैत। यत्र गीताया पुस्तकं स्थाप्यते तत्र सर्वाण्यपि तीर्थानि समागतानि भवन्ति। सर्वे देवाः ऋषयः योगिनः पन्नगाश्च तत्र नारदादयो पारसः तत्र समायान्ति। यत्र गीता विचारश्च पठनं पाठनं श्रुतं तस्याहं निश्चितं पृथ्वी निवसामि सदैव हि। अब यत्र गीतायाः विषये विचारः क्रियते, गीता पठनं क्रियते, पाठनं क्रियते, गीता च श्रूयते, तत्र अहं सदैव निवसामि इति भगवान् गीता महात्म्यस्य प्रारम्भे वदति। एकाध्यायं तु यो नित्यं पठते भक्ति संयुतं रुद्रलोकमवाप्नोति गणो भूत्वा मुसेच्चिरम्। तत्र गीताया वयम् एकम् अध्यायं पठेम, श्लोकम् एकं श्लोकं पठेम, अर्धं वा श्लोकं पठेम, पुनः गीतां पठेम। गीता व्याख्यान आयोजनस्य मुख्यम् उद्देश्यं यत् भगवतः मुखात् साक्षात् मुखकमलात् समुद्भूता एषा गीता अस्माकं दैनन्दिन जीवने, अस्माकं स्वाध्याये, अस्माकं प्रवचने, अस्माकं चिन्तने, अस्माकं विचारे, अस्माकं परिवारे, अस्माकं वातावरणे, अस्माकं समग्रेपि जीवने प्रतिपदं प्रतिफलं प्रतिक्षणं तिष्ठेत, येन वयं तत्र भगवता प्रदत्ता इमे विचाराः एतत् चिन्तनं च स्वीये जीवने तत्र अङ्गीकृत्य सत्यम् एतत् दुर्लभं मानसो जन्म इति यत् कथ्यते तं धन्यं कुर्याम। अन्येभ्यः एतत् मार्गः सुलभः नास्ति। बहवः जनाः संस्कृतं न जानन्ति। अतः यदि संस्कृतं भाषां जानाति, तस्य भावार्थं जानाति, भाषां यः जानाति स यदि गीता सदृशं ग्रन्थं पठते चेत् तस्य भावार्थं सरलेन सहजतया च अवगन्तुं शक्नोति। अन्येभ्यः एतावती सहजता तत्र नास्ति तेषां भाग्ये। अतः वयम् एतस्य अवसरस्य नूनमेव लाभं स्वीकुर्मः, स्वयमपि गीतां पठेम, पुनः जनान् अपि गीतां पठितुं प्रेरयेम। यथा तत्र मनुष्यस्य परमपुरुषार्थः अस्ति यत् सः जीवन्नेव सुखियां तत्र मुक्तिविषये चिन्तयेत्। तत्र सुखम् ऐन्द्रिकं दोत्या देहयोगेन देहिनां सर्वत्र लभ्यते देवात् यथा दुःखम् अयत्नतः। यथा यतनेन विना मनुष्य जीवनं दुःखं प्राप्नोति, तदेव सुखम् ऐन्द्रियकं दोत्या देवयोगेन देहिनां। देवयोगेन वयं ये देहिनः स्मः ते
दैवात् सर्वत्र लभ्यते। सर्वत्र नाम सर्वास्वपि योनिषु तत्र ऐन्द्रियकं सुखं लभ्यते। तस्य कृते बहु चिन्तनं बहुविध विचाराः तत्र अन्यच्च न करणीयमस्ति। अतः वयम् अस्मिन् व्याख्याने ये तत्र मुख्यवक्तृत्वेन अस्माकं मार्गदर्शनं कृतवन्तः तेषां ये विचाराः आसन् तद् तैः विचारैः सम्बद्धः भावार्थं स्वीकृत्य वयं स्वीयजीवने अपि तत् स्वीकृत्य तत्र गीतायाः लाभं स्वीकुर्मः। पुनः जनानपि प्रेरयेम। अस्य सत्रस्य समायोजकेभ्यः गृहे गृहे संस्कृतमिति योजना शिक्षकेभ्यः सुभाषितैः अभिषिच्य तत्र तेभ्यः वर्धापनानि ददामि यत् भवताम् एतत् सत्रम् अत्यन्तं सार्थकमासीत्। भवदीय परिश्रमः तत्र श्लाघनीयः अस्ति। ये शिक्षकाः एतावत् पर्यन्तं मञ्चे न वदन्ति अथ च ये समक्षं नायान्ति तेपि एतादृशकार्यक्रमे अग्रे समागत्य स्वकीयं वाक्कौशलं स्वकीयं बौद्धिकचिन्तनं स्वकीयं च तत्र संस्कृतशिक्षकस्य यत् कौशलं संस्कृतशिक्षकेन यत् कौशलम् अर्जनीयमस्ति तत् नूनमेव प्राप्नुवन्तु। कश्चिदात्मसङ्क्रान्तिरन्यस्य विशेषयुक्ता यस्योभयं साधु सुशिक्षकाणां पुरी प्रतिष्ठा भवितव्येव। कालिदासः वदति यत् यस्य उभयमपि तत्र अस्माकम् उपनिषत्सु वर्णितं स्वाध्यायं प्रवचनाभ्यां मा प्रमदितम्। प्रमादो वै मृत्युः। प्रमादः एव अस्माकं मृत्युः। वयं प्रमादं न कुर्मः। स्वाध्यायादपि न पुनः प्रवचनादपि। स्वाध्यायं नाम स्वकीयम् अध्ययनं स्वयं पठनं स्वाध्याय पुनः प्रवचनाभ्यां यदस्माभिः पठितमस्ति तस्य पाठनं तस्य प्रवचनं तस्य बहिरानयनं तस्य प्रकटनं तस्य प्रसारः। तो एतदेव गीता अस्मभ्यं शिक्षते। तो तावत् एतदेव उक्त्वा तत्र समायोजकेभ्यः अस्य कार्यक्रमस्य वर्धमानानि दत्त्वा पुनः ये अस्माकं कृते अत्र समयं कल्पितवन्तः तेभ्यः धन्यतां स्मृत्य अथ च आन्लैन् शिक्षकाः ये सर्वदा अपि अत्र समागत्य गृहे गृहे तेषां ये लघु भ्रातरः सन्ति अत्र समागत्य सर्वदेव आन्लैन् तत्र उद्घाटनसत्रं भवतु समापनं भवतु अथ च बौद्धिकसत्रं भवतु अथ च एषः कार्यक्रमः भवतु। ये अस्माकम् आन्लैन् विचक्षणाः सन्ति संस्कृतानुरागिणः शिक्षकाः ते सर्वदेव अत्र समागत्य गृहे गृहे संस्कृत बान्धवानाम् उत्साहं वर्धयन्ति कार्यक्रमं तत्र सार्थकं कुर्वन्ति। तेभ्योऽपि अहं किञ्चित् तत्र आत्मीयभावेन धन्यताम् आविष्करोमि इति वक्तुं किञ्चित् अहं सङ्कोचं करोमि। भवन्तः सर्वदेव एवमेव समागते एतेषाम् उत्साहं वर्धयन्तु। पुनश्च एते अपि अस्माभिः सार्धमेव चलित्वा संस्कृतसमुपासनां समाचरेयुः। एतदेव अस्माकम् उद्देश्यम् अस्ति। सङ्गच्छध्वं संवदध्वं संवोमनांसि जानतां देवा भावै यथा पूर्वं संविद्यानाम् उपासते। एतदेव विरमामि। भवेत् तावत् शुभं मङ्गलं। जयतु संस्कृतं जयतु भारत। प्रकटे
सर्वधर्मान् परित्यज्य शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। नमो नमः सर्वेभ्यः। उत्तर प्रदेश संस्कृत संस्थानेन गृहे गृहे संस्कृतम् इति योजनायाः अङ्गत्वेन सम्भाषण कक्षाणां माध्यमेन गीतागौरवम् आधृत्य अनेकाः कार्यक्रमाः समाचर्यन्ते। तस्य अन्तर्गते आयोजिते गीता सुगीता कर्तव्या इति कार्यक्रमे अस्मिन् भवतां समेषामपि हार्दं स्वागतम् अभिनन्दनं च। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य गीतायाः च केचन समुपासकाः अस्मन्मध्ये समागताः सन्ति। तावत् अहं संस्कृतविदुषाः नित्यनिरन्तरं संस्कृतसमुपासनायां निमग्नाः समस्तसमन्वयक महोदयाः अस्माकं मार्गदर्शनं कृतवन्तः। तेषां समेषामपि अहं हार्दं धन्यवादं ज्ञापयामि। योजना समन्वयने, कक्षा प्रबन्धने, प्रशिक्षक प्रबन्धने च निरन्तरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्रीमन्तः धीरज मेधानी महाभागाः, श्रीमन्तः दिव्यरंजन महाभागाः, सुश्री राधा शर्मा महोदया, श्रीमन्तः अनिल गौतम महाभागाः इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। तत्रस्य प्रेरणादायकाय अस्मत् संरक्षकाय मान्य निदेशकाय विनय श्रीवास्तव महोदयाय हार्दं धन्यवादं विज्ञापयामि। संस्थानेन सञ्चालितायाः समग्र सम्भाषण योजनायाः या पर्यवेक्षणं करोति तस्यै योजना सर्वेक्षिकायै डॉक्टर चंद्रकला सात्या महोदयायै हार्दं धन्यवादं विज्ञापयामि। समग्र प्रशिक्षणं येषां नेतृत्वे सम्पद्यते तादृशं प्रशिक्षण प्रमुखाय सुधीष्ट कुमार मिश्र महाभागाय अपि अहं हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे अस्मिन् मंगलाचरण संस्थान गीतिका स्वागत गीतं वक्तव्यम् इति एतेषु भागग्रहणं ये कृतवन्तः तेभ्यः प्रशिक्षकेभ्यः संचालिका महोदयायै अत्र समुपस्थितानां ऑनलाइन कक्षाणां वरिष्ठ प्रशिक्षकेभ्यः अन्येभ्यः समुपस्थितेभ्यः सामाजिक संस्कृतानुरागिभ्यः च हार्दं धन्यवादं ज्ञापयामि। सादरं सर्वेभ्यः तावत् पुनः पुण्येन पुनरेकवारं धन्यवादाः। सादरं नमस्काराः। आम्, भवत्यै अपि बहुशः धन्यवादः महोदय। एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र इव। एको मन्त्रः तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। इदानीं कार्यक्रमस्य समाप्तिकालः आगतः। कार्यक्रमस्य अन्तिमे चरणे अहं शान्तिमन्त्रस्य कृते श्रीमती अर्चना राय वर्यां प्रार्थयामि। महोदय भवती आगत्य शान्तिमन्त्रेण सह कार्यक्रमं समापयन्तु। सर्वेभ्यो नमो नमः। अत्र उपस्थितानां कृते हार्दं स्वागतम् अभिनन्दनं च करोमि। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतिवाणी। सदने सदने जन जन वदने जयतु चिरं कल्याणी। जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जला प्रतिशारा। चल चल कल कल प्रवहतु दिशि पावनि संस्कृति धारा। पावनि संस्कृति धारा। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृति वाणी। ओम सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामया। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवाद।
तदेकवारं वदतु हिन्द्या यत् गीतमासीत् हिन्द्यां नास्ति वदतु एकवारम् जि महोदय एकस्मिन् पुस्तकतः भवत्या किं वदते